श्रेयति राजाय विवेकानंद सूरये सच्चित् सुख स्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे। श्री गुरुभ्यो नमः। हरिः ओम्। यथाग्नेर्दाहिका शक्ति रामकृष्णे स्थिता हिया सर्वविद्या स्वरूपान्तां शारदां प्रणमाम्यहम्। ओं नमो ब्रह्मादिभ्यो ब्रह्म विद्या संप्रदाय कर्तृभ्यो वंशऋषिभ्यो नमो महद्भ्यो गुरुभ्यः। सर्वोपप्लवरहितः प्रज्ञानघनः प्रत्यगर्थो ब्रह्मैवाहमस्मि। ओम। श्रुतिस्मृतिपुराणानामालयं करुणालयं नमामि भगवत्पादशङ्करं लोकशङ्करम्। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शांति शांति शांतिः। कुत्र वयं स्मः? न व्यर्थाय भिक्षाचर्यं चरन्तीति वर्तमानदेशात् अर्थवादः अयं न तु विधायकः प्रत्ययः कश्चित् श्रूयते। लिङ्लोट् प्रत्यानाम् अन्यतमोऽपि विधायकप्रत्ययो न श्रूयते। तस्मात् अर्थवादमात्रेण श्रुतिस्मृतिविहितानां यज्ञोपवीतादीनां साधनानां न शक्यते परित्यागः कारयितुम्। यज्ञोपवीत्ये इदं सर्वं पठितं खलु? पूर्वं पठितं। यज्ञोपवीत्ये वाचीता याजयेद्यजेतवा पारिव्राज्ये तावदध्ययनं विहितं वेदसंन्यसनात् रुद्रस्तस्मात् न संशयति। स्वाध्याय एवोत्सृज्यमानो वाचमिति च ज्ञापस्तम्भः ब्रह्मोज्झं वेदनिन्दा च कौटसाक्ष्यं सुहृद्वृद्धः सुहृद्वधः गर्हितान्नाद्ययोः जग्धिः पुरापानसमाः इति वेदपरित्यागे दोषश्रवणात्। अत्र व्यर्थाय भिक्षाचर्यं चरन्ति इत्यनेन सन्न्यासाश्रमः तत्रापि परमहंसपरिव्राजकसन्न्यासाश्रमः उच्यते इति भाष्यकाराणां व्याख्या आसीत्। अत्र प्रथमं स एव आश्रमः किमर्थमुच्यते इति किञ्च इदं वाक्यं सन्न्यासमेव विदधाति। ब्रह्मज्ञानार्थं सन्न्यासाश्रमः स्वीकर्तव्यः इति बोधयति भाष्यकाराणां योजना आसीत्। तत्र पूर्वपक्षः एवं प्रस्तुतः अत्र इदं वाक्यम् अथ भिक्षाचर्यं चरन्ति अथ व्युत्थाय भिक्षाचर्यं चरन्ति इति वाक्यं सन्न्यासविधायकं भवितुं नार्हति। अथ व्युत्थाय अवगतं वैदं वर्तमानापदेशः तत्र लिङ्लोट् तव्यप्रत्ययेषु विधायकप्रत्ययेषु अन्यतमः अत्र न श्रूयते। अतः अयम् अर्थवादः एव। अथ भिक्षाचर्यं चरन्ति केनापि प्रकारेण ब्रह्मज्ञानं सम्पादनीयम् इत्येव अर्थः। सन्न्यासाश्रमः स्वीकर्तव्यः इत्यत्र तात्पर्यं नास्ति विधायकशब्दात्। अतः अर्थवादवाक्यं स्वीकृत्य यज्ञोपवीत्ये वाधीयेत इति विधिप्रत्ययः श्रूयते। तत्र यत्र विधिप्रत्ययः श्रूयते तमर्थं यत्र च विधिप्रत्ययो न श्रूयते तेन विधिप्रत्ययः यस्मिन् श्रूयते तस्य अर्थस्य बाधः क्रियते। भवन्तः कियन्तः बुद्धिमन्तः इति पूर्वपक्षी सिद्धान्तिनं दूषयति। यज्ञोपवीत्ये बाधीयेत याजयद्यजेतवा पारिव्राज्ये तावदध्ययनं विहितं वेदसंन्यसनात् शूद्रस्तस्मात् असंन्यसेति च
स्वाध्याय एव उत्सृज्यमानो वाचम् इति वाचमिति वाचस्तम्भः ब्रह्मोच्छम् ब्रह्मनिन्दा च कौटसाक्ष्यम् सुहृद्वधः गर्हितान्नाद्ययोः जग्धिः सुरापानसमाधि च ब्रह्मोच्छम् इति वेदपरित्यागः सुरापानसमम् इत्युक्तम् वेदपरित्यागे दोषश्रवणात् उपासने गुरूणां वृद्धानाम् अतिथीनां होमे उपासने गुरूणां वृद्धानाम् अतिथीनां होमे जप्यकर्मणि भोजने आचमने स्वाध्याये च यज्ञोपवीतिः स्यात् तथा कदा उपासने गुरूणां वृद्धानां अतिथीनां उपासने होमे जप्यकर्मणि भोजने आचमने स्वाध्याये च यज्ञोपवीतिः स्यात् इति पारिव्राजक धर्मेषु च गुरूपासन स्वाध्याय भोजनाचमनादीनां कर्मणां श्रुतिस्मृतिषु कर्तव्यतया चोदितत्वात् तत्र गुरूणां वृद्धानाम् अतिथीनां यद्यपि होमो नास्ति जप्यकर्म वर्तते भोजनं वर्तते आचमनं वर्तते स्वाध्यायश्च वर्तते अत्र अष्टौ कर्माणि युक्तानि अष्टसु कर्मसु सप्तकर्माणि पारिव्राज्ये सन्न्यासाश्रमेऽपि सन्ति भोः सन्ति चेत् एते सप्तापि कर्माणि यज्ञोपवीतं विना कर्तुं न शक्यन्ते इति कृत्वा सः अयज्ञोपवीतिः कथं भविष्यति सन्न्यासी अपि यज्ञोपवीतिः एव इति पूर्वपक्षः परिव्राजक धर्मेषु च गुरूपाध्याय भोजनाचमनादीनां कर्मणां स्मृतिषु कर्तव्यतया चोदितत्वात् गुरुवाद्युपासनात्वेन यज्ञोपवीतस्य विहितत्वात् तत्परित्यागो नैव अवगन्तुं शक्यते यद्यप्येषणाभ्यः व्युत्थानं विधीयते एव तथापि पुत्राद्येषणाभ्यस्तिसृभ्य एव व्युत्थानं तत् सर्वस्मात् कर्मणः कर्मसाधनाच्च व्युत्थानम् व्युत्थाय अथ भिक्षाचर्यं चरन्ति यद् एषणाभ्यः व्युत्थानं विधीयते एव कथं विधीयते कारिकायाः अर्थः किञ्चित् कारिका वेदसन्न्यासनात् शूद्र तस्मात् वेदं न शूद्रः तस्मात् वेदं यदि ज्ञातं ततः परं स्वाध्याय एव उत्सृज्यमानो वाचम् तद्वा आमां तत्र स्वाध्यायः एव उत्सृज्यते चेत् तदेव सामान्यं वाक् भवति तन्न कर्तव्यम् इति आपस्तम्भेन उक्तम् उत्सृज्यमानः सः बहिष्कृतः इत्यर्थः स्वाध्यायं चेत् उत्सृजति सः किम् उत्सृज्यमानः बहिष्क्रियते सः तस्मात् तेन सह पश्यतु स्वाध्याय एव उत्सृज्यमानो वाचम् इति यः स्वाध्याय ब्राह्मणो भूत्वा स्वाध्यायं न करोति कृतं स्वाध्यायं त्यजति तेन सह न भाषणीयम् इत्युक्तम् उत्सृज्यमानो वाचम् तेन सह वार्तालापादिकं धर्मशास्त्रादिकम् अधीनम् अवश्यं वेदाध्ययनं कर्तव्यं वेदाध्ययनं च यज्ञोपवीतं विना न सम्भवति इत्यस्ति इति कृत्वा कथम् अयज्ञोपवीतिः सन्न्यासी भवेत् इति पृच्छति यद्यप्येषणाभ्यो व्युत्थानं विधीयते एव तथापि पुत्राद्येषणाभ्यस्तिसृभ्य एव व्युत्थानं तत् सर्वस्मात् कर्मणः कर्मसाधनाच्च व्युत्थानं सर्वपरित्यागे च अश्रुतं कृतं स्यात् श्रुतं च यज्ञोपवीतादि आपितं च स्यात् सत्यं भवत् एषणात्रयमुक्त्वा एषणात्रयात् व्युत्थानमुक्तम् अपेक्षितं चेत् व्युत्थानम् अथ व्युत्थाय भिक्षाचर्यं चरन्ति इत्युक्तौ एतस्मात् त्रिभ्यः व्युत्थानम् उच्यताम् पुत्रेषणा सर्वस्मादपि व्युत्थानम् इति किमर्थं कल्पयन्ति सन्न्यासो न सर्व यज्ञोपवीतादिभ्यः व्युत्थानं नास्ति एषणात् त्रिभ्यः एव व्युत्थानम् अतः तेन किं भवति यदि इदं च श्रूयते एवमेव श्रूयते एवम् अकृत्वा भवदुक्तरीत्या व्याख्यानं क्रियते चेत् श्रुतस्य हानिः अश्रुतस्य कल्पना इति दोषः अयमेकः अपरः दोषः आयाति इति कृत्वा सर्वपरित्यागे अश्रुतं च कृतं स्यात् श्रुतं यज्ञोपवीतादि स्थापितं स्यात् तथा महानपराधः किं विहित अकरण प्रतिषिद्धाचरणनिमित्तः विहितं यज्ञोपवीतादि धारणं तद् अकरणप्रयुक्तं सर्वपरित्यागः एतावता अनोक्तः तत् क्रियते प्रतिषिद्धं च क्रियते इति प्रसिद्धाचरणनिमित्तः कृतः स्यात्
तस्मात् यज्ञोपवीतादि लिङ्गपरित्यागः अन्धपरम्परैव अन्धपरम्परा आमाम् यज्ञोपवीतं वेदांश्च सर्वं तद्वर्जयेद्यतिः इति श्रुतेः तादृशं भवान् वेदं वदति चेत् अन्यं वेदम् अहं वदामि किं यज्ञोपवीतं वेदांश्च सर्वं तद्वर्जयेत् यतिः नियमवान् यः इन्द्रियनिग्रहवान् यः सः सर्वं त्यक्तुं शक्नोति इति श्रुतिरेव वदति। अपि च आत्मज्ञानवरत्वात् सर्वस्याः उपनिषदः आत्मा द्रष्टव्य श्रोतव्यो मन्तव्यः इति हि प्रस्तुतम्। तच्च आत्मैव साक्षादपरोक्षात् ब्रह्म सर्वान्तरः अशनायादि सर्वसंसारधर्मवर्जितः इत्येवं विज्ञेयः इति तावत् प्रसिद्धम्। सर्वाहीयम् उपनिषदेवं परा इति विध्यन्तरशेषत्वं तावन्नास्ति यतो नार्थवादः। भवन्तः अयमर्थवादः इति भवतां प्रक्रिया वर्तते। अयमर्थवादः इति किमर्थं वदसि? अयमर्थवादः कदापि नार्हति। इदं तु मया पूर्वमेव साधितं। तत्त्वसमन्वयादित्यस्मिन् सूत्रे इत्यस्मात् चतुस्सूत्री इति सूत्रभाष्ये यत् आरम्भिकसूत्रचतुष्टयं वर्तते तत्र अयमेव अंशः साधितः इति कृत्वा सिद्ध केवलं कार्यपरवाक्यस्यैव प्रामाण्यं न सिद्धपरवाक्यस्यापि प्रामाण्यं भवितुमर्हति। वेदान्तानामपि स्वार्थे तात्पर्यं वर्तते इति यदा व्यवस्थापितम् तदा मां प्रति एतादृशः प्रश्नः कर्तुं न शक्यते। यज्ञोपवीतं तद् किञ्च उपनिषदां सर्वेषाम् आत्मज्ञानपरत्वं नाम उपनिषत् भवतां कोऽभिप्रायः उपनिषत् सर्वमपि कश्चन विधिर्वर्तते तस्य विधेः कस्यचित् अर्थवादः। अर्थवादं कथं वदन्ति इत्युक्तौ तत्र विधौ कर्ता अपेक्षते कर्तारं विना विधिर्न भवितुमर्हति इति कृत्वा कर्तृस्तुतिपरतया कर्ता हे कर्तः त्वम् अत्यन्तं समर्थोऽसि त्वं साक्षात् वस्तुतः ब्रह्म त्वं चन्द्रः त्वम् इन्द्रः इति स्तुतिं कुर्वन्ति खलु तयैव रीत्या श्रुतिरपि अत्यन्तं कर्म यद्वर्तते पौण्डरीकादि कर्म यद्वर्तते ज्योतिष्ठोमादि कर्म यद्वर्तते तत् बह्वायाससाध्यं बह्वायाससाध्ये कर्मणि कर्ता अयमेव इति कृत्वा कर्ता स्तोतव्यः। अरे निरुद्धा त्वं कीदृशम् आत्मानं किं मन्यसे त्वं शूरोऽसि हनुमानसि किं तादृशोऽसि इत्युच्यते चेत् वस्तुतः बलं नास्ति चेदपि करोति अयम् एवमेव तद्वत् श्रुति वेदः अपि त्वं ब्रह्मासि इति कर्तारं स्तौति स्तौति चेत् अयम् अन्धो भूत्वा सर्वं यज्ञादिकं करिष्यति अहं ब्रह्मास्मि इति आत्मन्यमानः इति योजनां कुर्वन्ति। भगवत्पादाः तन्नेच्छन्ति विधिपरत्वं नास्ति एतेषाम् अत्र उपासना इदम् इदम् अयम् अर्थवादः उपनिषदाम् आत्मज्ञानसाधने शुद्धबुद्धमुक्तस्वभावात्मक परिपूर्ण सच्चिदानन्दात्मक परब्रह्म निरूपणे वेदान्तानां तात्पर्यं वर्तते इति वयम् असकृतवोचामः इति वयम् असकृतवोचामः। सः आत्मज्ञानपरत्वात् सर्वस्याः उपनिषदः किमर्थम् आत्मा द्रष्टव्यः आत्मा श्रोतव्यः आत्मा मन्तव्यः इति हि प्रस्तुतम्। आत्मा केवलम् उपनिषत् चेत् अर्थवादश्चेत् आत्मा किमर्थं मन्तव्यः आत्मा किमर्थं श्रोतव्यः आत्मा किमर्थं निदिध्यासनीयः खलु। ज्योतिष्ठोमः ज्ञात ज्योतिष्ठोमः द्रष्टव्यः ज्योतिष्ठोमो मन्तव्यः ज्योतिष्ठोमः निदिध्यासितव्यः इत्यस्ति वा? आत्मा किमर्थम् अत्र तात्पर्यं वर्तते सर्वस्याः अपि श्रुतेः अत्रैव तात्पर्यम्। एतत् साधनाङ्गतयैव इतरत् सर्वं योजनीयम् इति हि प्रस्तुतम्। इदानीं किम् आत्मा द्रष्टव्य श्रोतव्यो मन्तव्यः इति प्रकृते प्रस्तुतम्। स च आत्माकः यत् साक्षात् अपरोक्षात् ब्रह्म इति कहोलप्रश्ने प्रश्नकर्ता एव पृष्टम्। ब्रह्म वर्तते अहं सर्वे बहुभ्यः ऋषिभ्यः सकाशात् ज्ञातवान् अस्मि किम् अजनं किमिति यत् साक्षात् अपरोक्षात् ब्रह्मेति यत् सर्वान्तरः असनायादि सर्वसंसारधर्मवर्जितः इति उपनिषद्भ्यः मया ज्ञातमस्ति इति इदं सर्वं प्रसिद्धम्। इदं
इति इदानीं कहोलः वदति। तदा इदानीं सर्वाहीयम् उपनिषदः एवं परयति विध्यन्तरशेषत्वं तावत् नास्ति। कहोलः किं पृच्छति? आत्मा कीदृशः इति पृच्छति। आत्मा नाम यत् साक्षात् अपरोक्षात् ब्रह्म तत् प्रदर्शय इति पृच्छति। एषत आत्मा इति एषत आत्मा सर्वान्तरः, एषत आत्मा इति समाधानं वदति। कथमो याज्ञवल्क्य सः सर्वान्तरः इति पुनः पृच्छति। यदि विधिशेषत्वमेव अस्ति इदं सर्वम् एतादृशं परम्परा किमर्थं खलु? इदं सर्वम् आत्मा इत्युच्यते चेत् पर्याप्तम्। अतः सः तस्य तम् आत्मानमुक्त्वा तस्य आत्मनः सर्वसंसारधर्मवर्जितत्वं च रूपम् उक्त्वा पश्यतु, कर्तृस्तुत्यर्थमिति ये वदन्ति ते विषये वदन्ति। कर्ता तु सर्वसंसारधर्मवान्। कर्ता अनिरुद्धं स्तोतुं द्वितीयस्य नाम किम्? कृष्णेन्दुः। कृष्णेन्दुः। कृष्णेन्दु। हे कृष्णेन्दु, त्वं हनुमानसि, तव वान् हनुमानसि, परन्तु तव बालं नास्ति इत्युक्तौ तव कोपः आगच्छति वा बलम् आगच्छति वा? बालः तपेः यद् मुख्यम जो पीछे होता है वो क्या बोलते हो? बालम न जायते वा? बालम। हाँ अच्छा हाँ ज्ञायते। ये तपेः यद् मुख्यं भो पृष्ठे भवति। अस्तु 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 ज्ञातं पुच्छं तद् इदानीं त्वं हनुमानसि, परन्तु तव पुच्छं तु सम्यक् नास्ति इत्यादिकम् उच्यते चेत् सम्यक् भवति वा? तात्पर्यं तत्र कथं वक्तव्यं? त्वं यदि इदानीं कर्ता त्वं शूरोऽस्ति इत्युक्तौ निर्गुणत्वं किमर्थं प्रतिपादनीयम्? कर्तृस्तुतिपरत्वे कर्ता लोकप्रसिद्धः कर्ता तु सगुणः। तस्य सुगुणस्य निर्गुणत्वं किमर्थं प्रतिपादनीयं भोः? व्यर्थं खलु? व्यर्थं। भवान् साक्षात् जय बजरङ्गबली अस्ति इत्युक्तौ बलं खलु उपपादनीयम्। त्वयि बलं नास्ति इति उच्यते चेत् हनुमतः इति स्तुतिकरणेन कः उपयोगः? एवं खलु? आमाम्। अशनायादि सर्वसंसारधर्मवर्जितत्वं यदा उक्तं तम् आत्मानमुद्दिश्य, तर्हि कर्तृस्थितिपरं किञ्चित् स्तौतमिदं न क्रान्तं न प्रक्रान्तम्, अपि तु अर्थान्तरमेव वदति इति स्पष्टमवगम्यते। तस्य स्वार्थे एव तात्पर्यमस्ति इति अवगम्यते। मन्तव्यः इति हि प्रस्तुतं। स च आत्मैव साक्षात् अपरोक्षात् सर्वान्तरः अशनायादि सर्वसंसारधर्मवर्जितः इत्येवं विज्ञेयः इति तावत् सिद्धम्। सर्वाहीयम् उपनिषदेवं परयति विध्यन्तरशेषत्वं तावन्नास्ति। अतो नवादः आत्मज्ञानस्य कर्तव्यत्वात् आत्मा च अशनायादिधर्मवान् न भवति इति साधनफलविलक्षणो ज्ञातव्यः। आत्मज्ञानं तु सम्पादनीयम्। आत्मज्ञानं कथं सम्पादनीयम्? आत्मा च अशनायादिधर्मवान् न भवति इति कृत्वा इदमेव खलु मया आरम्भेऽपि उक्तम्। कहोलः वा उषस्तिः वा कथम् एनं याज्ञवल्क्यं प्रश्नमपृच्छन् इत्युक्तौ यथा अयं गौः इत्युक्तौ गोः शृङ्गं गृहीत्वा अयं गौः अयं महिषः इति पृथक् प्रदर्श्यते, तथा आत्मानं प्रदर्शय इति पृष्टे तव मुखवदस्ति इति एषः आत्मा सर्वान्तरः इति समाधानम् उक्तवान्। तस्य कोऽर्थः? तव शरीरात् पृथक् आत्मानं प्रदर्शय इति पृच्छति। प्रदर्शयितुं शक्यते वा? न शक्यते। परन्तु नास्ति वा? अस्ति। तद्वदेव एषः आत्मा सर्वान्तरः इत्युक्तवान्। उक्तमुक्त्वा तस्य विशेषान् अपि उक्तवान्। सर्वधर्म अशनायाद्यतीतः इत्युक्तं। सर्वसंसारधर्मवर्जितः इति तस्य स्वरूपम् अवोचत्। एवं खलु? न आत्मज्ञान अशनायादि सर्वधर्मवान् न भवति इति कथं ज्ञातव्यः? सः आत्मा कथं ज्ञातव्यः? आत्मा अशनायादि धर्मवान् न भवति। मया लोके अशनायादि सर्वसंसारधर्मवत्तया प्रतीयमानं वस्तुतः अशनायादि सर्वधर्मरहितः इत्येव ज्ञातव्यम्। किमर्थं ज्ञातव्यम्? इदमपि मुख्यम्। आत्मा ज्ञातव्यः इत्युच्यते। ज्ञातम् अंशं पुनः किमर्थं ज्ञातव्यम्? आत्मा तु लोकतो एव ज्ञायते।
पुनः आत्मा ज्ञातव्यः इति श्रुतिः किमर्थं वदति इत्युक्तौ लोके येन रूपेण अहम् आत्मानम् अवगतवान् तेन रूपेण तु आत्मा मोक्षकारी नास्ति इति कृत्वा येन रूपेण इदानीं कर्तृभोक्त्रादिस्वरूपेण आत्मा खलु प्रतीयते तेन रूपेण ज्ञानम् अकिञ्चित्करं तद् विलक्षणधर्मेणैव ज्ञातव्यमिति आत्मा ज्ञातव्यः इति किमर्थम् अनेन मया आत्मा ज्ञातव्यः इति वचनमात्रेण निर्गुणं ज्ञातव्यमिति सिद्ध्यति कुतः सगुणस्तु ज्ञायते एव खलु आत्मा तत् किमर्थं ज्ञातव्यः खलु यः ज्ञातः सः किमर्थं ज्ञातव्यः कः न ज्ञायते निर्गुणः न ज्ञायते इति कृत्वा स एव ज्ञातव्यः इति तथैव योजयन्ति पश्यतु असनायाति धर्मवान् न भवति इति साधनफलविलक्षणो ज्ञातव्यः अतो व्यतिरेकेण आत्मनः ज्ञानम् अविद्या व्यतिरेकेण आत्मनो ज्ञानं विद्या अन्योसावन्योऽहमस्मीति न सवेद मृत्योस्तमृत्युमाप्नोति इहनानेव पश्यति एकदैवानुत्तिष्ठव्यम् एकमेवाद्वितीयं तत्त्वमसि इत्यादि श्रुतिभ्यः आत्मनः व्यतिरेकेण ज्ञानं सर्वं वर्तते ज्ञानम् अविद्या व्यतिरेकेण आत्मनः ज्ञानम् अविद्या अन्योसावन्योऽहमस्मीति आत्मा अन्यः इति भेदं न जानाति एवं समीचीनं सर्वा हि एवं पश्यतु साधन न आत्मज्ञान आत्मा च अशनायादिधर्मवान् न भवति साधनफलविलक्षणो ज्ञातव्यः अतो व्यतिरेकेण आत्मनो ज्ञानम् अविद्या आत्मा ज्ञातव्यः इति इदमेव मया उक्तम् आत्मा ज्ञातव्यः इति आत्मा ज्ञातव्यः श्रोतव्यो मन्तव्यो निधिध्यासितव्यः आत्मा ज्ञातव्यः इति ज्ञायते आत्मा केन रूपेण ज्ञातव्यः एवं रूपेण एव किम् अशनायादिधर्मवान् न भवति इति विलक्षणः आत्मा इति ज्ञातव्यः एवम् अज्ञात्वा अतो विलक्षणः सोऽपि साधनफलविलक्षणो न भवति सोऽपि साधनफलवान् एव अशनायादिमान् एव इति ज्ञानम् अविद्या एव भवति कुतः तत्त्वज्ञानम् इदानीमपि अस्ति तत् किमर्थं ज्ञातव्यम् मम बुभुक्षा अस्ति वा न वा अस्ति अशनायादेनैव तत् किमर्थं ज्ञातव्यं यतः ज्ञातव्यं वदति यन्न ज्ञातं तत् ज्ञातव्यं किं न ज्ञातं यत् वस्तु अशनायादि सर्वसंसारधर्म वर्तयामाति तद् वस्तुतः अशनायादि सर्वसंसारधर्मवन्न इति खलु ज्ञानं तद् अतो व्यतिरेकेण आत्मनो ज्ञानं विद्या अन्योसावन्योऽहमस्मीति न सवेद मृत्योस्तमृत्युमाप्नोति य इह नानेव पश्यति एकथैवानुद्रष्टव्यम् एकमेवाद्वितीयं तत्त्वमसि इत्यादि श्रुतिभ्यः क्रियाफलं साधनं च अशनायादि सर्वसंसारधर्मातीतात् आत्मनः अन्यदविद्या विषयम् क्रियाफलसाधनं यद्वर्तते क्रियया फलं तत्फलसाधनार्थं तत्साधनादिकम् इति वर्तते इदम् अशनायादि सर्वसंसारधर्मातीतात् आत्मनः अन्यत् यद्वर्तते सर्वमपि अविद्याविषयमेव तत्रैव सर्वं किम् आयाति क्रिया फलं साधनं सर्वम् आगमिष्यति यत्र हि द्वैतमिव भवति अन्योसावन्योऽहमस्मीति न सवेद अथ ये अन्यथा अतो विदुः इत्यादि वाक्यशतेभ्यः न च विद्याविद्येकस्य पुरुषस्य सह भवतः विरोधात् तमः प्रकाशाविव तस्मात् आत्मविदः अविद्याविषयः अधिकारः आत्मविदः अविद्याविषयः अधिकारः न द्रष्टव्यः क्रियाकारकफलभेदरूपः मृत्योस्तमृत्युमाप्नोति इत्यादि निन्दितत्वात् सर्वक्रियासाधनफलानां च विद्याविषयाणां तद्विपरीतात्मविद्यया हातव्यत्वेन इष्टत्वात् न च विद्याविद्ये एकस्य पुरुषस्य तः भवतः पश्यतु अनेन श्रुतिशतेन किं ज्ञायते अविद्यया एव आत्मनः अशनायादिमत्वं वास्तविकं तु अशनायाद्यतीतत्वम् इति आत्मनि वस्तुतः अशनायाद्यतीतत्वम् अविद्यया अशनायादिमत्वम् इति
इदम् उभयं विद्या अविद्या च युगपत् एकक्षणावच्छेदेन भवतः वा न भवतः विरोधः इति कृत्वा विद्याविद्ये एकस्यैव पुरुषस्य एकक्षणावच्छेदेन आत्मा निर्गुणः सगुणश्च इति वक्तुं न शक्यते। कुतः? यदा अहं फोन भाषे तदा अत्र ध्वनिरायाति वा? न न न न न नायाति खलु? नायाति। न च विद्याविद्ये कस्य पुरुषस्य सह भवतः विरोधात् तमः प्रकाशौ विसः भवतः वा न भवते। तस्मात् आत्मविदः विद्याविषयः आत्मविदः अविद्याविषयः अधिकारो न द्रष्टव्यः। यस्य आत्मज्ञानं जातं तस्य अविद्याविषये अधिकारो नास्ति। क्रियाकारकफलभेदरूपः मृत्योस्तमृत्युमा इति यः अविद्याविषयः अधिकारः मृत्योस्तमृत्युमाप्नोति इत्यादि निन्दितत्वात् आत्मज्ञानिनः किं नास्ति? अविद्याविषयः अधिकारो नास्ति। अधिकारो नास्ति इत्यस्य को अर्थः? इदानीं कर्म कर्तव्यम्, एतत् कर्म कर्तव्यम्, भवता यज्ञ इदानीं किं प्रश्नः पृष्टः? कः प्रश्नः पृष्टः? यज्ञोपवीत सन्यासिनापि यज्ञोपवीतादिकं कर्तव्यं, गुरुसेवादिकं कर्तव्यम्, अतः गुरुसेवादिकं कर्तुं यज्ञोपवीतम् अपेक्षते, अतः सन्यासिनापि यज्ञोपवीतादिकं न त्यक्तव्यम्, अतः सन्यासलिङ्गम् इति किञ्चित् नास्ति इति प्रश्ने कृते आत्मज्ञानं यस्य स्वाभाविकम् उत्पन्नं सः इदानीम् अत्र पश्यन्तु। यदा इदं रजतम् इति भ्रमो जातः, किञ्चित् कालानन्तरं नेदं रजतम् अपि तु शुक्तिः इति भ्रमश्च निवृत्तः, ततः परमपि शुक्तिः इति व्यवहारो भवति वा? ततः परमपि रजतमिति व्यवहारो भवति वा? न भवति खलु? यदा आत्मानम् अहम् अब्रह्म इत्यगच्छम्, वस्तुतः अकर्तारम् आत्मानं कर्ता इत्यवगतवान् भ्रान्तिवशात्, भ्रान्तिश्च निवृत्ता, आत्मा कर्ता नास्ति इति मया अवगतम्, आत्मा च कर्ता नास्ति इत्यवा अवगतम्, तर्हि मयि कर्तृत्वं नास्ति, तर्हि कस्यचित् कर्मणः कर्ता अहं न भवामि, तदपि चेत् कर्ता न भवामि। अयं विशेषः मयि कर्तृत्वे नास्ति खलु इति कृत्वा अविद्याविषयः अधिकारः यः वर्तते सः ब्रह्मविदः न कल्पनीयः इति कृत्वा ब्रह्मविदः यज्ञोपवीतादि अधिकारो नास्ति। किं करोति? इदानीं पश्यन्तु, ज्योतिष्ठोमेन स्वर्गकामो यजेत इति वाक्यम्। इदं वाक्यं कं प्रति प्रवर्तते? यमुद्दिश्य इदं वाक्यं प्रवर्तते तत् खलु, अन्यथा सामान्यवाक्यमेव स्वीकुर्वन्तु। अनिरुद्ध केशे कृष्णेन्दु द्वौ स्तः, रामकृष्णमध्ये द्वावेव छात्रौ स्तः वा? न स्तः, अन्येपि सन्ति। भवन्तो गत्वा द्वौ गत्वा पाठं पठतः इति पृष्टे इतरेषां बोधः किमर्थं न ज्ञायते, किमर्थं बोधो न जायते? ते अत्र नाधिकृतम्। अस्मिन् कर्मणि तेषाम् अधिकारो नास्ति, यजमानेन न योजितौ इति कृत्वा पाठार्थं सर्वे समूहे भवन्तः सन्ति, भवन्तौ द्वौ स्तः, पाठार्थं गच्छतः इत्युक्तौ भवन्तौ द्वावेव आगच्छतः, इतरे सर्वे अन्यत्रैव गच्छन्ति खलु? एवमेव स्थितिः। अत्रैव पश्वादीनां ज्योतिष्ठोमेन स्वर्गकामो यजेत इत्यस्मात् बोधो न भवति। पुनः यस्य अधिकारः तस्य खलु बोधः। तद्वदेव अत्र ज्योतिष्ठोमय ब्रह्मविदस्ति, ब्रह्मविद् यः वर्तते सः अग्निष्टोमादिवाक्यं पश्यति चेदपि ततः तस्य बोधो न भवति। मां प्रति न वदति, बोधो न भवति इत्यस्य मां प्रति न वदति खलु? यदा परीक्षाकाले कश्चित् पुस्तकं दृष्ट्वा लिखति, कश्चन पुस्तकम् अदृष्ट्वा लिखति। यः इन्विजिलेटर् अस्ति सः उक्तवान् पुस्तकं निष्कासय, पुस्तकं निष्कासय इत्यस्य क्रिया इत्यस्यां क्रियायां कः अधिकारी? यः पुस्तकं दृष्ट्वा लिखति तथा खलु। अन्य इतरस्तु तस्मात् वाक्यात् बोधमेव नावगच्छति, तस्य सम्बन्धः एव नास्ति। तत्र बोधो न भवति वा? बोधस्तु भवति, परन्तु मां प्रति नोक्तम् इति सः जानाति। तद्वत् इमानि वाक्यानि पश्यन्नपि ब्रह्मविद् आत्मविषयतया न जानाति।
कुतः मां प्रति नोच्यते कुतः अहं मयि कर्तृत्वं नास्ति यस्य कर्तृत्वं वर्तते तं प्रति उच्यते इमानि वाक्यानि इति सः चिन्तयति सम्यक् अस्ति तस्मात् आत्मविदः विद्याविषयः अधिकारो न द्रष्टव्यः क्रियाकारकफलभेदरूपः सत्योत्समृत्योप्नोति इत्यादि निन्दितत्वात् सर्वक्रियासाधनफलानां च विद्याविषयाणां तद्विपरीतविद्यया आतव्यस्य सर्वक्रियासाधनफलानां च अविद्याविषयाणां तद्विपरीत आत्मज्ञानविद्यया आत्मविद्यया आतव्यस्य इष्टत्वात् यज्ञोपवीतादि साधनानां च तद्विषयत्वात् तद्विषयत्वं नाम अविद्याविषयत्वात् तस्मात् असाधनफलस्वभावात् आत्मनः अन्यविषया विलक्षणा एषणा उभयश्चेते साधनफले एषणे एव भवतः यज्ञोपवीतादेः तत्साध्यकर्मणां च साधनत्वात् उभयश्चेते एषणे एवेति हेतुवचनेन अवधारणात् यज्ञोपवीतादिसाधनात् तत्साधनेभ्यः कर्मभ्यः अविद्याविषयत्वात् एषणारूपत्वात् च ध्यासितव्यरूपत्वात् च व्युत्थानं उपसंहारं कुर्वन्ति कथम् उपसंहारं कुर्वन्ति आत्मा कथं ज्ञातव्यः सर्वक्रियासाधनफलानां च अविद्याविषयाणां तद्विपरीत सर्वक्रियासाधनफलरहित आत्मविद्यया क्रिया सर्वक्रियासाधनफलरूप लौकिकं यदात्मज्ञानं वर्तते तदात्मज्ञानं स्थातव्यम् यज्ञोपवीतानि साधनानि सर्वाणि अविद्याविषयाणि तस्मात् असाधनफलस्वभावः आत्मनः स्वभावात् आत्मनः आत्मापेक्षया अन्यविषया विलक्षणा एषणा कुतः उभे साधनफले भवतः एषणे उभे एते साधनफले एषणे एव भवतः यज्ञोपवीतादेः तत्साध्यकर्मणां च साधनत्वात् उभे एते एषणे एवेति हेतुवचनेन अवधारणात् यज्ञोपवीतादिसाधनात् तत्साध्येभ्यश्च साधनात् तत्साध्येभ्यः कर्मेभ्यः अविद्याविषयत्वात् एषणारूपत्वात् च ध्यासितव्यरूपत्वात् च व्युत्थानं विधिस्थितमेव अवगतं वा वाक्यम् हलो तेन किं पृष्टम् एषणात्रयेण किं विवक्षितम् एषणात्रयं नाम उभयश्चेते एषणे इत्यनेन साधनेषणा फलैषणा इत्येव पर्यवस्यति साधनं च यज्ञोपवीतादे इदानीं साधनैषणा फलैषणा यज्ञोपवीतादिषु साधनं तत्फलं यज्ञोपवीतादिसत्त्वे यत् कर्म क्रियते तत् साध्यम् इदम् उभयमपि त्यक्तव्यम् उभयश्चेते एषणे भवतः इत्यनेन श्रुतिवाक्येन साधनं साध्यम् इत्येव अभिमतम् तत्र साधनमपि त्यक्तव्यम् साध्यमपि त्यक्तव्यम् इति उभयश्चेते एषणे एव भवतः कुतः पश्यतु तेन पूर्वं किमुक्तम् एषणात्रयं वर्तते एषणात्रिभ्यः एव संन्यासः सर्वस्मात् संन्यासो नास्ति इत्युक्तम् एषणात्रिभ्यः इति कथं वदति मया वृथा न कल्प्यते एषणात्रयम् उक्त्वा श्रुतिरेव वदति उभयश्चेते एषणे भवतः इत्युक्तम् एषणात्रयम् उक्त्वा तत्त्रयमपि द्वयोरन्तर्भावः कृतः साधनेच्छा फलेच्छा इति स्वीकृत्य साधनेच्छायां साधनं नाम यज्ञोपवीतादि फलं नाम यज्ञोपवीतादि सत्त्वे यत् कर्म तत् उभे इदं द्वयमपि त्यक्तव्यमिति श्रुत्यैव उक्तं भोः इति कृत्वा सर्वत्यागः कर्तव्यः इति श्रुतेरेव तात्पर्यम् इति कृत्वा अत्र मया नूतनं किमपि कल्प्यते इति मा चिन्तयन्तु इति वदतु उभयश्चेते एषणे एव भवतः इति हेतुवचनेन अवधारणं कृतं निश्चयः कृतः निश्चय किमुक्तं यज्ञोपवीतादेः तत् यज्ञोपवीतादिसत्त्वे यत् साध्यं कर्म तेषामपि त्यागः तस्मात् तत् साध्येभ्यः कर्मभ्यः अविद्याविषयत्वात् एषणारूपत्वात् च ध्यासितव्यरूपत्वात् च व्युत्थानं ततः विधिस्थितमेव ननु उपनिषदः आत्मज्ञानपरत्वात् व्युत्थानश्रुतिः आत्मज्ञानपरत्वात् व्युत्थानस्तुतिः तत्स्तुत्यर्था
न विधिः न विधित्सित विज्ञानेन समानकर्तृकत्वश्रवणात् न अन्यकर्तव्येन कर्तव्यस्य समानकर्तृत्वेन वेदे कदाचिदपि श्रवणं सम्भवति। कर्तव्यानामेव हि अभिशवहोपभक्षणानां यथाश्रवणम् अभिषुच्य हुत्वा भक्षयन्ति तद्वत् आत्मज्ञानैषणाव्युत्थानभिक्षाचर्याणां कर्तव्यानाम् एव समानकर्तृकत्वं श्रवणं भवेत्। अविद्याविषयत्वाच्च एषणात्वाच्च अर्थप्राप्त एव आत्मज्ञानविधेरेव यज्ञोपवीतादिपरित्यागः न तु विधातव्यः इति चेन्न। सुतरामात्मज्ञानविधिनैव विहितस्य समानकर्तृकत्वश्रवणेन दार्ढ्योपत्तिः तथा भिक्षाचर्यस्य। इदम् अत्यन्तं रमणीयं समाधानं वदति। इदं अस्य प्रघट्टकस्य एते अंशाः मुख्यभूताः। इदानीं वदन्ति उपनिषदः भवदुक्तरीत्या उपनिषदः आत्मज्ञानपराः इत्यत्र विवादो न, परन्तु व्यर्थाय इति श्रुतिः आत्मज्ञानं स्तौति, कर्तारं न स्तौति, आत्मज्ञानं स्तौति। भेदः अस्ति। व्यर्थाय इति श्रुतिर्वर्तते खलु, तद् आत्मज्ञानस्तुतिः तत्र उक्ता, तत्र विधिर्नास्ति। आत्मानं विदित्वा व्यर्थाय भिक्षाचर्यं चरन्ति इति एकमेव वाक्यं वर्तते। समानकं पश्यतु, आत्मानं विदित्वा व्यर्थाय भिक्षाचर्यं चरन्ति इति वाक्यम् आत्मज्ञानस्य व्यर्थानस्य भिक्षाचरणस्य च कर्ता एक आत्मज्ञानं विदित्वा व्यर्थाय आत्मानं विदित्वा व्यर्थाय भिक्षाचर्यं चरन्ति इति वाक्येन आत्मज्ञानवेदने व्युत्थाने भिक्षाचर्ये च एक एव कर्ता प्रतीयते। इदं ज्ञायते वा? समानकर्तृकयोः पूर्वकाले अहं गत्वा भुक्त्वा गच्छामि इत्युक्तौ अन्यः भुङ्क्ते अहं गच्छामि इत्यर्थो वा? न न न, पूर्वकाले यः अहमस्मि सः एव इदं कार्यं कृत्वा तत् करिष्यामि खलु। सः भिक्षाचर्यं चरन्ति, आत्मानं विदित्वा व्युत्थाय भिक्षाचर्यं चरन्ति इति वाक्यश्रवणात् आत्मज्ञाने यः कर्ता, व्युत्थाने यः कर्ता, भिक्षाचर्ये स एव कर्ता इति प्रतीयते। सर्वत्र एकेव कर्ता प्रतीयते। आत्मज्ञानस्य व्युत्थानस्य भिक्षाचर्यस्य च एकेव कर्ता प्रतीयते समानकर्तृकयोः पूर्वकाले इति नियमः। आत्मज्ञानं यदा कर्तव्यं व्युत्थानभिक्षाचर्यं चापि कर्तव्यम् इत्यङ्गीकर्तव्यम्। कुतः? अभिषुच्य हुत्वा रक्षयन्ति इति एकं पूर्वकाण्डे अभिषुच्य हुत्वा रक्षयन्ति इति वाक्ये अभिषवाः सोमलता खण्डनं सोमरसग्रहणं होमः भक्षणम् इति अभिषुच्य हुत्वा भक्षयन्ति इत्यनेन चत्वारः अंशाः उक्ताः। किं? सोमलता खण्डनं, सोमरसग्रहणं, होमः भक्षणम् इति चत्वारि विधानि। परन्तु तत्र यदा समानकर्तृकयोः पूर्वकाले इत्यनेन उक्तम् अभिषुच्य इति यमन्तक्त्वाप्रत्ययेन प्रयोगः कृतः, तेन किम् अवगम्यते? अभिशवने हवने भक्षणे च एकेव कर्ता प्रतीयते खलु। अभिशवनं तत्र किं कर्तव्यं? सोमलता खण्डनं, सोमरसग्रहणं, होमः भक्षणमिति चत्वारि कर्माणि। चतुर्षु कर्मसु एकेव कर्ता प्रतीयते। कुतः? तत्र समानकर्तृकयोः पूर्वकाले इति सूत्रात्। तत्र एकमपि विधाय सर्वमपि कर्तव्यमिति अङ्गीक्रियते। तद्वत् आत्मज्ञान एषणाव्युत्थान भिक्षाचर्यामपि कर्तव्यमेव। समानकर्तृकत्वश्रवण अकर्तव्यता कुमपि नास्ति। अवगतं वा? विषयः गृहीतो वा? पश्यतु, ननु उपनिषदः आत्मज्ञानपरत्वात् व्युत्थानश्रुतिः इत्यर्थवादः न विधिः न विधिः न विधिच्छितज्ञान। उपनिषदः आत्मज्ञानपरत्वात् व्युत्थानश्रुतिः स्तुत्यर्था तत्स्तुत्यर्था न विधिः न विधिच्छितविज्ञानेन समानकर्तृकत्वश्रवणात् न ह्यन्यकर्तव्येन कर्तव्यस्य समानकर्तृकत्वेन वेदे कदाचिदपि श्रवणं सम्भवति। कर्तव्यानामेव हि
भक्षणानां यथा श्रवणम् अभिषुप्य कृत्वा भक्षयन्ति इति तद्वत् आत्मज्ञानैषणाव्युत्थानभिक्षाचर्याणां कर्तव्यानामेव समानकर्तृकत्वश्रवणं भवेत्। अविद्याविधेयत्वात् एषणात्वात् अर्थप्राप्तिरेव आत्मज्ञानविधेरेव यज्ञोपवीतादिपरित्यागः न तु विधातव्यः इति चेत् न। सुतराम् आत्मज्ञानविधिनैव विहितस्य समानकर्तृकत्वश्रवणेन दार्ढ्योत्पत्तिः तथा भिक्षाचर्यस्य यत् पुनरुक्तं वर्तमानादेशादर्थवादस्थितिरिति। अवगतं खलु? अत्र इदानीं समाधानं किं वदति? आत्मज्ञान विज्ञानेन महोदय विदित्सित विज्ञानेन समानकर्तृकत्व श्रवणात् विदित्सित विज्ञानेन इत्यस्य तात्पर्यं तत् पुनः एकवारं विधातुमिष्टा विदित्सिता। आम् तत्र पश्यतु तत् किं तात्पर्यं सम्यक् अवगन्तव्यम्। अत्र सः किं पृच्छति? व्यर्थाय भिक्षाचर्यं चरन्ति इति वाक्यश्रवणात् आत्मानं विदित्वा व्यर्थाय भिक्षाचर्यं चरन्ति इति व्यप् श्रूयते। व्यप् श्रवणेन सर्वेषां समानकर्तृकत्वं प्रतीयते। आत्मज्ञाने असलु आत्मज्ञानं एकैव कर्ता। तर्हि यथा व्यर्थाने भिक्षाचरणे च कर्तव्यता प्रतीयते आत्मज्ञानेपि इदानीं कर्तव्यता प्रतीयते। अभिषुच्य हुत्वा भक्षयन्ति इत्यस्मिन् वाक्ये सोमलता खण्डन सोमलता ग्रहण होम भक्षणे त्रिष्वपि होम अथवा चतुर्षु सर्वत्र विधिरस्ति इत्यङ्गीक्रियते। तद्वदेव आत्मज्ञान एषणाभ्युत्थान भिक्षाचरणान्यपि कर्तव्यानि। आत्मज्ञानं कर्तव्यम्, एषणाभ्युत्थानं कर्तव्यं, भिक्षाचरणं कर्तव्यम् इत्यङ्गीकृत्यैव समानकर्तृकत्वम् उपादनीयम्। तस्य कोऽर्थः? भवद्भिरुच्यते आत्मा अकर्तृस्वभावः इति। इदानीं परन्तु आत्मा कर्तृस्वभावः इति जातं। कुतः? आत्मज्ञानं कर्तव्यमित्येव जातं। कर्तृत्वः इत्येव निर्दिष्टं। तदा समाधानं वदन्ति ओ अत्र आत्मज्ञानमात्रं विधेयं व्युत्थानं अतः व्युत्थानं यज्ञोपवीतादिपरित्यागः यः वर्तते तन्न विधातव्यम्। असंग आत्मज्ञानस्य कर्तव्यं तथा तदा पृच्छति असंग आत्मज्ञानस्य कर्तव्यता नास्ति खलु इति चेत् कर्म इतस्तः गच्छन्ति इति एव कारणवशात् अविद्याविषयत्वा आत्मज्ञानविधिनैव विहितस्य समानकर्तृकत्वश्रवणेन दार्ढ्योत्पत्तिः तथा भिक्षाचर्यस्य। यत् अवगतं वा? किं समाधानं वक्तुमिच्छति? अत्र एतेषां त्रयाणां विधानं नास्ति, केवलम् आत्मज्ञानमेव विधातव्यम्। असङ्गस्य आत्मज्ञानस्य विधानं न सम्भवति इति खलु न प्रष्टव्यम्। कर्मसाधनादि यज्ञोपवीतादिभिः कर्मसाधनैः यज्ञोपवीतादिभिः अत्र उपयोगो नास्ति। अतः यज्ञोपवीतादिपरित्यागम् अर्थात् सिद्धम्। यज्ञोपवीतादिपरित्यागः यः वर्तते सः अर्थात् सिद्धः। एषणादिः अविद्यायामेव अन्तर्भवति। विद्यावताम् आत्मज्ञानवताम् यज्ञोपवीतादिपरित्यागः स्वाभाविक एव। अतः तत् कल्पनीयस्य अपेक्षा नास्ति। केवलम् आत्मज्ञानविधिनैव व्यर्थानसिद्धौ समानकर्तृकत्वश्रवणम् किमर्थम् इत्युच्यते चेत् दार्ढ्यार्थम् इति। अत्र एकः अंशः इतोपि वर्तते। प्रवेशस्य योजनीयमस्ति। तत्र तत् सृष्ट्वा तदेवानुप्राविशत् इत्यत्रापि द्वाप्रत्ययः श्रूयते। तत्र समानकर्तृकत्वं नास्ति चेत् तद् स्वाप्रयोगः अस्ति। तमंशं वयं श्वः पठामः। ओम शांति शांति शांतिः। हरिः ओम तत्सत्। श्रीरामकृष्णार्पणमस्तु।
स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय ते नमः। रामकृष्णाय ते नमः।